अथ नवमोऽध्यायः श्रीभगवानुवाच इदन्तु ते गुह्यतयम् प्रयोक्ष्याम्यनुसूयवे ज्ञानम् विज्ञानसहितम् यज्ज्ञात्वा मोक्षसे शुभाद् राजविद्या राजगुह्यम् पवित्रमिदमुत्तमम् प्रत्यक्षावगमम् धर्म्यम् सुसुखम् कर्तुमव्ययम् अश्रद्धधानाः पुरुषा धर्मस्यास्य परन्तप अप्राप्य माम् निवर्तन्ते मृत्युसंसारवर्त्मनि मया ततमिदम् सर्वम् जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहम् तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थो ममात्मा भूतभावना यथाकाशस्थितो नित्यम् वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्स्थानीत्युपधारय सर्वभूतानि कौन्तेय प्रकृतिम् यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहम् प्रकृतिम् स्वामवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमम् कृत्स्नम् अवशम् प्रकृतेर्वशात् न च माम् तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनमसक्तम् तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति माम् मूढा मानुषीम् तनुमाश्रितम् परम् भावमजानन्तो मम भूतमहेश्वरम् मोघाशा मोघकर्माणो मोघज्ञाना विचेतसः राक्षसीमासुरीम् चैव प्रकृतिम् मोहिनीम् श्रिता महात्मानस्तु माम् पार्थ दैवीम् प्रकृतिमाश्रिता भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततम् कीर्तयन्तो माम् यतन्तश्च दृढव्रता नमस्यन्तश्च माम् भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो माम् उपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहम् कर्तुरहम् यज्ञः स्वधाहमहमौषधम् मन्त्रोऽहमहमेवाज्यमहमग्निरहमहुतम् पिताहमस्य जगतो माता धाता पितामहः वेद्यम् पवित्रमोङ्कार ऋक्साम यजुरेव च गतिर्भर्ता प्रभु साक्षी निवास शरणम् सुहृत् प्रभवः प्रलयास्थानम् निधानम् बीजमव्ययम् तपाम्यहमहम् वर्षम् निगृह्णाम्युत्सृजामि च अमृतम् चैव मृत्युश्च सदसच्चाहमर्जुन त्रैविद्या माम् सोमपा पूतपापा यज्ञैरिष्ट्वा स्वर्गतिम् प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमश्नन्ति दिव्यान् दिवि देव भोगान् ते तम् भुक्त्वा स्वर्गलोकम् विशालम् क्षीणे पुण्ये मर्त्यलोकम् विशन्ति एवम् त्रयी धर्ममनुप्रपन्ना गतागतम् कामकामा लभन्ते अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमम् वहाम्यहम् येऽप्यन्यदेवता भक्ता यजन्ते श्रद्धयान्विता तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहम् हि सर्वयज्ञानाम् भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्यवन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्या यान्ति मदयाजिनोऽपि माम् पत्रम् पुष्पम् फलम् तोयम् यो मे भक्त्या प्रयच्छति तदहम् भक्त्युपहृतमश्नामि प्रयतात्मना यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुफलैरेवम् मोक्षसे कर्मबन्धनैः सन्न्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यति समोऽहम् सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रिय ये भजन्ति तु माम् भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् शूद्राचारो भजते मामनन्यभाक् साधुरिव समन्तव्य सम्यग् व्यवसितो हि स क्षिप्रम् भवति धर्मात्मा शाश्वत् शान्तिम् निगच्छति कौन्तेय प्रतिजानीये न मे भक्तः प्रणश्यति माम् हि पार्थ व्यपाश्रित्य येऽपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रास्तेऽपि यान्ति पराम् गतिम् किम् पुनर्ब्राह्मणाः पुण्या भक्ता राजर्षयस्तथा
अनित्यम असुखम लोकम इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मदयाजी मां नमस्कुरु मामे वैश्यसि युक्त्वैव मात्मानं मत्परायणः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योग शास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः।